गणेशाय नमः ॐ परमात्मने नमः अथ पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः श्रीभगवानुवाच मूर्ध्वमूलमधः शाखम् अश्वत्थम् प्राहुरव्ययम् पर्णानि यस्तं वेद सवेदवित अथश्चोर्थं प्रसृतास्तस्य शाखाः गुणप्रवृद्धा विषयप्रवालाः अथश्च मूलानि संततानि कर्मानुबन्धेनि मनुष्यलोके तो न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा तत पदम तत्परी मजितव्यं यस्म गता न निवर्तं भूय तमे चाद्यम पुषम प्रपजे यत प्रवृत्ति प्रसृता पुराणी निर्माहाजित संगदोषाध्यात्म विवृत्त काम द्वंदमुक्ता सुख दुखसंज्ञ ग्यमूाप्यय तत न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धामपरमं मम मम मा, इवांशो जीवलोके जीवभूतः सनातनः मनसिष्ठानीन्द्रियाणि प्रकृतिस्थानि कश्यति शरीरं यदवाप्नोति यच्चाप्युत्रामतीश्वरः गृहीत्वेतानि संयाति वायुर्गन्धानि वाशयात् श्रोत्रं च रसनं घ्राणमेव च विषयानुपसेवते उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः यतन्तो योगिनश्चैनम् पश्यत्मस्थित यतनोपिता नैनम पश्यचेतस यदागतजो जगद्धासखिल यच्चंद्रमसी यच्चानौ तेजो विधिमाश्य भूता धारायाम्य हम मोजस पुष्णा चौषधी सर्वा सोमो भूतम अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहं द्वाविमौ पुरुषौ लोके शरश्चाक्षर एव च चरे सर्वाणि भूतानि कोटस्थो अक्षर उच्चते उत्तम पुरुषत्वन्यः परमाग्नेत्यदाहृतः यो लोकत्रयमाविश्य विभर्तव्यीय ईश्वरः यस्मात् शरमतीतोहं अक्षरादपि चोत्तमः अतोस्मि लोके वेदेच प्रतिष्ठित पुरुषोत्तमः यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् स सर्वविद्भजति सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्ण संवाद पुरुषोत्तम योगो नाम पंचदशोध्याय